స్టార్ట్ చేయమ్మా మనస్వి. జో నా పేరు మనస్వి. నేను 5 తరగతిలో చదువుతున్నాను. మా అమ్మగారి పేరు జగదీశ్వరి, మా నాన్నగారి పేరు మారుతి. ఈ రోజు నేను 9th చాప్టర్ టెస్ట్ ఇవ్వబోతున్నాను. ఓం శ్రీకృష్ణాయ పరమాత్మనే నమః. అథ నవమోऽధ్యాయः। రాజవిద్యా రాజగుహ్యయోగः। శ్రీభగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే। జ్ఞానం విజ్ఞానసహితం యజ్ఞాత్వా మోక్షसे शुभात्। రాజవిద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం कर्तुमव्ययम्। అశ్రద్ధధానాః పురుషాः ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యుసంసారవర్త్మని। మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని న చాహం తేషు అవస్థితः న చ మత్స్థాని భూతాని పశ్య మే యోగమైశ్వరం। భూతభృन्न च भूतस्थः ममात्मा भूतभावनः। यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमः तथा सर्वाणि भूतानि मत्स्थानीति वधारय। अहं सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिका कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनमसक्तं तेषु तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरं। हेतुरानेन कान्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तः मम भूतमहेश्वरं। मोघाशामोघकर्माणः मोघज्ञानाभिचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं स्थिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्ते नन्यमनसः ज्ञात्वा भूताधिमव्ययं। सततं कीर्तयन्तो मां यतन्तश्च कृतव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहं क्रतुरहं यज्ञः स्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्यमहमग्निरहं हतं। पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः रुक्सामयजुरेव च गते भर्ता प्रभुः साक्षी निवासशरणं सुहृत् प्रभव प्रलयस्थानं निदानं बीजमव्ययम्। तपाम्यहमहं वर्षं निगृह्णामि सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। त्रैविद्या मां सोमुपाः पूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिविदेव भोगान्। ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मध्यलोकं विशन्ति। एवं तयि धर्ममनुप्रपन्नाः गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय जगद्विप तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम्। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च वन्दिते। यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽपि मां। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयुज्यति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः। यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम्। शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि। समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम्। अपि चेत् दुराचारः भजते मामनन्यभाक् साधुरेव च मन्तव्यः सम्यग् व्यवसितो हि सः। क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति। मां हि पार्थव्यपाश्रित्य ये स्युः पापयोनयः स्त्रियो वैश्याः सदा शूद्राः तेऽपि यान्ति परां गतिम्। किं पुनर्ब्राह्मणाः पुण्याः भक्ता राजर्षयः सदा अनित्यमसखं लोकमिमं प्राप्य वचस्व मां। मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैष्यसि युक्त्वैवमात्मानं मत्परायणः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। జై గురుదత్త మనస్వి, చాలా బాగా చెప్పావమ్మా. మహాప్రాణాలు అక్కడక్కడ లైట్ గా పలికావు. అదొక్క మిస్టేక్ తప్ప ఇంకెక్కడ ఏ మిస్టేక్ లేదు. మెమొరీ మిస్టేక్ అని ఇంకేం లేదు. మహాప్రాణాలు
మహాప్రాణాలు అక్కడక్కడ చాలా లైట్ గా పలికావు, చాలా లైట్ గా. అదొక్కటి కొంచెం చూసుకో, మహాప్రాణాలు ఇంపార్టెంట్ కదా. అదొక్కటి కొంచెం చూసుకో. జై గురుదత్త. చాలా బాగా చెప్పావు.